येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु प्राजापत्यम् पवित्रम् क्षुतोद्यामगुम् हिरण्मयम् तेन ब्रह्मविदो भयम् भूतम् ब्रह्म मुमीमहे इन्द्रः सुनीति सह मा पुनातु सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रवृणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु ॐ देवस्य सवितः प्रसवे अश्विनो बाहुभ्याम् पूष्णो हस्ताभ्याम् अश्विनोर्भेषज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि देवस्य सवितः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वती भेषज्येन बीजायान्नाद्यायाभिः